श्रीमद् वाल्मीकि रामायणम् अरण्यकाण्डं चतुष्षष्टितमः सर्गः। स दीनो दीनया वाचा लक्ष्मणं वाक्यमब्रवीत्, शीघ्रं लक्ष्मण जानीहि गत्वा गोदावरीं नदीम्, अपि गोदावरीं सीता पद्मान्यानयितुं गता। एवं मुक्तस्तु रामेण लक्ष्मणः पुनरेव हि नदीं गोदावरीं रम्यां जगाम लघुविक्रमः। तां लक्ष्मणस्तीर्थवतीं विचित्वा राममब्रवीत्, नैनां पश्यामि तीर्थेषु क्रोशतो न शृणोमि शृणोति मे, कं नु सा देशमापन्ना वैदेही क्लेशनाशिनी। नहितं वेद्मि वै राम यत्र सा तमुद तनुमध्यमा। लक्ष्मणस्य वच श्रुत्वा दीनसन्तापमोहितः राम समभिचक्काम स्वयं गोदावरीं नदीं। सतामुपस्थितो रामः क्वसित्तेत्येवमब्रवीत्, भूतानि राक्षसेन्द्रेण वदार्हेण ह्यतामपि, नतां शशंसु रामाय तथा गोदावरी नदी। ततः प्रचोदिता भूतैः शंसत्रास्मै प्रियामिति, न च साह्यवदत् सीतां पृष्ठा रामेण शोचता। रावणस्य च यत्तद्रूपं कर्माप्पि च दुरात्मनः, ध्यात्वा भयातु वैदेहीं सा नदीन शशंसः। निराशस्तु तया नद्या सीताया दर्शने कृतः, उवाच रामः सौमित्रीं सीता दर्शनकर्षितः। एषा गोदावरी सौम्या किञ्चिन्न प्रतिभाषते, किं तु लक्ष्मण वक्ष्यामि समेत्य जनकं वचः। मातरं चैव वैदेह्या विना तामहमप्रियं, यामे राज्यविहीनस्य वने वन्येन जीवतः। सर्वं व्यपानयच्छोकं वैदेही क्वनुसागता, ज्ञातिवर्गविहीनस्य वैदेही मध्यम पश्यतः। मन्ये दीर्घो भविष्यन्ति रात्रयो मम जाग्रतः, मन्दाकिनीं जनस्थानम् इमं प्रश्रवणं गिरिं, सर्वाण्यनुचरिष्यामि यदि सीता हि लभ्यते। एते महामृगा वीरा मामीक्षन्ते पुनः पुनः, वक्तु कामायिहं हि मे इङ्कितान्युपलक्षये। तांस्तु दृष्ट्वा नरव्याघ्रो राघवः प्रत्युवाचः, क्वसीतेति निरीक्षन् वै बाष्पसंरुद्धया गिरा। एवमुक्ता नरेन्द्रेण ते मृगा सहसोत्थिताः, दक्षिणाभिमुखा सर्वे दर्शयन्तो नभस्थलं। मैथिली ह्रियमाणा सा दिशं यामभ्यपद्यत, तेन मार्गेण गच्छन्तो निरीक्षन्ते नराधिपं, येन मार्गं च भूमिं च निरीक्षन्ते स्म ते मृगाः। पुनर्वनदन्तो गच्छन्ति लक्ष्मणेनोपलक्षिताः, तेषां वचन सर्वस्वं लक्षयामास चेङ्कितम्। उवाच लक्ष्मणो धीमान् ज्येष्ठं भ्रातरमार्तवत्, क्वसीतेति त्वया पृष्टा यदि मे सहसोत्थिताः, दर्शयन्ति क्षितिं चैव दक्षिणां च दिशं मृगाः। साधु गच्छावहे देव दिशामेतां च नैऋतीं, यदि तस्यागमः कश्चिदार्या वा सा तलक्ष्यते। बाडमित्येव काकुत्स्थः प्रस्थितो दक्षिणां दिशं, लक्ष्मणानुगतः श्रीमान् वीक्षमाणो वसुन्धराम्। एवं सम्भाषमाणौ तावन्योन्यं भ्रातरावुभौ, वसुन्धरायां पतितपुष्पमार्गं पश्यतां, पुष्पवृष्टिं विपतितां दृष्ट्वा रामो महीतले। उवाच लक्ष्मणं वीरो दुःखितो दुःखितं वचः, अभिजानामि पुष्पाणि तानि मानीह लक्ष्मण।
अपिनन्दानि वैदेह्या मया दत्तानि कानने मन्ये सूर्यश्च वायुश्च मेदिनी च यशस्विनी अपि रक्षन्ति पुष्पाणि प्रकुर्वन्तो मम प्रियम् एवमुक्त्वा महाबाहुर्लक्ष्मणं पुरुषशभम् उवाच रामो धर्मात्मा गिरिं प्रस्रवनाकुलम् कच्चित् क्षितिभृतां नाथ दृष्ट्वा दृष्टा सर्वाङ्गसुन्दरी रामा रम्ये वनोद्देशे मया विरहिता त्वया रुद्धो ब्रवीद्वि गिरिं तत्र सिंहशुद्रमृगं यथा तां हेमवर्णां हेमाङ्गीं सीतां दर्शय पर्वत यावत्सानूति सर्वाणि न ते विध्वंसयाम्यहम् एवमुक्तस्तु रामेण पर्वतो मैथिलीं प्रति दर्शयन्निव तां सीतां नादर्शयत राघवे ततो दाशरथी राम उवाच च शिलोच्चयम् मम बाणाग्निर्निर्दग्धो भस्मीभूतो भविष्यसि असेव्यः सर्वतश्चैव निस्तृणद्रुममपल्लवः इमां वा सरितं चाद्य शोषयिष्यामि लक्ष्मण यदि नाख्याति मे सीतामद्य चन्द्रनिभाननाम् एवं प्ररुषितो रामो विधक्षन्निव चक्षुषा ददर्श भूमौ निष्क्रान्तं राक्षसस्य पदं महत् त्रस्ताया रामकाङ्क्षिण्या प्रधावन्त्या इतस्ततः राक्षसेनानुसृप्ताया वैदेह्याश्च पदानि तु ससमीक्ष्य परिक्रान्तं सीताया राक्षसस्य च भग्नं धनुष्यतूनि च विकीर्णं बहुदारतं सम्भ्रान्तहृदयो रामः शशंस भ्रातरं प्रियं पश्य लक्ष्मण वैदेह्या कीर्णाः कनकबिन्दवः भूषमानां हि सौमित्रे माल्यानि विविधानि च तप्तबिन्दुनिकाशैश्च क्षतजबिन्दुभिः आवृतं पश्य सौमित्रे सर्वतो धरणीतलं मन्ये लक्ष्मण वैदेही राक्षसैकामरूपिभिः भित्त्वा विभक्ता वा भक्षिता वा भविष्यति तस्या निमित्तं सीताया दुर्यो द्वयोर्विवदमानयोः बभूव युद्धं सौमित्रे घोरं राक्षसयोरिह मुक्ता मनिचितं छेदं रमणीयं विभूषितं धरण्यां पतितं सौम्य कस्य भग्नं महद्धनुः राक्षसानामिदं वत्स सुराणामथवापि वा तरुणादित्यसङ्काशं वैदूर्यगुलिकाचितम् विशीर्णं पतितं भूमौ कवचं कस्य काञ्चनं छत्रं शतशलाकं च दिव्यमाल्योपशोभितं भग्नदण्डमिदं सौम्य भूमौ कस्य निपातितं काञ्चनो रच्छदाश्चेमे पिशाचवदना सखराः भीमरूपा महाकाया कस्य वा निहतारणे दीप्तपावकसङ्काशो भृतिमान् समरध्वजः अपविद्वश्च भग्नश्च कस्य साङ्गामिको रतः रताक्षमात्रा विशिका तपनीय विभूषणाः कस्ये मे निहता भाना प्रकीर्णा घोरदर्शनाः शरावरौ शरैः पूर्णौ विध्वस्तौ पश्य लक्ष्मण प्रतोदाभि शुहस्तोऽयं कस्य वा सारथिर्हतः कस्ये मे पुरुषव्याघ्र शयाते निहतौ युधि चामरग्राहिणौ सौम्य सोष्णीषम मानो कुण्डलौ पदवी पुरुषस्येषौ व्यक्तं कस्यापि रक्षसः वैरं शतगुणं पश्य मम तैर्जीवितान्तकम्
सुघोर हृदयै सौम्य राक्षसै कामरूपिभिः हृता मृता वा वैदेही भक्षिता वा तपस्विनी न धर्मस्त्रायते सीतां ह्रियमाणां महावने भक्षितायां हि वैदेह्यां मृतायामपि लक्ष्मण के हि लोकप्रियं कर्तुं शक्ता सौम्य ममेश्वराः कर्तारमपि लोकानां शूरं करुण वेदितं वेदिनम् अज्ञानादमन्येरन् सर्वभूतानि लक्ष्मण मृदुं लोकहिते युक्तं दान्तं करुणवेदिनं निर्वीर्य इति मन्यन्ते नूनं मां त्रिदशेश्वरः त्रिदशेश्वराः मां प्राप्य हि गुणो दोषः संवृत्तः पश्य लक्ष्मण अद्यैव सर्वभूतानां रक्षसामभवाय च संहृत्यैव शशिज्योत्स्नां महान् सूर्य इवोदितः संहृत्यैव गुणान् सर्वान् मम तेजः प्रकाशते नैव यक्षा न गन्धर्वा न पिशाचा न राक्षसाः किन्नरा वा मनुष्या वा सुखं प्राप्स्यन्ति लक्ष्मण ममास्त्र बाणसम्पूर्णमाकाशं पश्य लक्ष्मण असम्पातं करिष्यामि ह्यद्यत् त्रैलोक्यचारिणां सन्निरुद्ध ग्रहस्यम्भावारितनिशाकरं विप्रनष्टान मरुद्भास्कर द्युतिसंवृत्तमं विनिर्मतिस्तशैलाग्रं शुष्यमानजलाशयन् लाशयं द्वस्तद्रुमलतागुल्मं विप्रनाशित सागरम् त्रैलोक्यं तु करिष्यामि संयुक्तं कालकर्मणा न ते दुःशालिनीं सीतां प्रदास्यन्ति ममेश्वराः अस्मिन् मुहूर्ते सौमित्रे मम द्रक्ष्यन्ति विक्रमं नाकाशमुत्पत्ति पतिष्यन्ति सर्वभूतानि लक्ष्मण मम चाप गुणोन्मुक्तै बाणजालै निरन्तरम् अर्दितं मम नाराजै ध्वस्तभ्रातं भ्रान्तमिव द्विजं समाकुलममार्यादं जगत् पश्याद्य लक्ष्मण आकर्णपूर्णै ऋषुभिर् जीवलोकदुरावरैः करिष्ये मैथिली हितोरपि शाच मराक्षसं मम रोषप्रयुक्तानां विशिकानां बलं सुराः द्रक्ष्यन्त्यद्य विमुक्ता विमुक्तानामपमर्षादूरगामिनां नैव देवा न दैतेया न पिशाचा न राक्षसाः भविष्यन्ति मम क्रोधा त्रैलोक्ये विप्रनाशिते देवतानवयक्षाणां लोकाये राक्षसामपि बहुधा निपतिष्यन्ति बाणौघैः शकलीकृताः निर्मयादानि माल्लोकान् करिष्याम्यद्य सायकैः कृतां मृतां वा सौमित्रे न दास्यन्ति ममेश्वराः तथा रूपां हि वैदेहीं न दास्यन्ति यदि प्रियां नाशयामि जगत् सर्वं त्रैलोक्यं सचराचरं यावद्दर्शनमस्या वै तापयामि च सायकैः इत्युक्त्वा क्रोधतां राक्षः स्फुरमाणोष्टसम्पुटः वल्कलाजिनमाबद्ध्य जटाभारमबन्धयत् तस्य क्रुद्धस्य रामस्य तथा भूतस्य धीमतः त्रिपुरं जगृषः पूर्वं रुद्रस्यैव बभौ तनुः लक्ष्मणादतरचाधाय रामो निष्पीड्य कार्मुकं शरमादाय सन्दीप्तं घोरमाशीविशोपमम् सन्ददे धनुषी श्रीमान् रामः परं पुरञ्जयः युगान्ताग्निरिव क्रुद्ध इदं वचनमब्रवीत् यथा जरा यथा मृत्युर्यथा कालो यथा विधिः नित्यं न प्रतिहन्यन्ते सर्वभूतेषु लक्ष्मण तथाहं क्रोधसंयुक्तो न निवार्योऽस्मि संशयम् पुरेवत्मे चारुदति
दधीमनिन्दिता दिशन्ति सीतां यदि नाद्य मैथिलीं सदेव गन्धर्वमनुष्यपन्नगां जगत्सशैलं परिवर्तयाम्यहम्। इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अरण्यकाण्डे चतुष्षष्टितमः सर्गः।